ॐ श्रौत्रार्हन्ति जनिर्गुणैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभ्रुविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य उणादिप्रकरणं पठन्तः स्मः। तत्रापि उणादिप्रकरणस्य तृतीयस्य पादस्य आरम्भः जातः वर्तते। अस्य प्रथमः पाठः अस्माकं क्रमे पाठः सम्पन्नः अभूत्। तत्र अस्माभिः सर्वादौ चित्वर छत्वर धीवर पीवर मीवर चीवर तीवर नीवर गह्वर कट्वर संयद्वराः इति सूत्रं पठितम्। अत्र चित्वरादयः शब्दाः निपातिताः। सर्वस्मिन्नपि शब्दे किं किं निपातितम् इति विस्तरेण अस्माभिः तत्र पठितम्। तदनन्तरम् अपि च एतेषां शब्दानाम् अर्थविचारः अपि कृतः। ततः इण्सिञ्जिदीङ्मुष्यविभ्यो नक् इति सूत्रम् अस्माभिः पठितम्। तत्र श्वरचप्रत्ययान्ताः गतसूत्रेण शब्दाः निपातिताः। अत्र तु नक् इति प्रत्ययप्रसङ्गः, नाम एभ्यः धातुभ्यः इणादिभ्यः नक् इति भवति इति। ततः तत्र इनः सिनः जिनः दीनः उष्णः ऊनः इत्यादीनि उदाहरणानि अत्र साधितानि। तदनन्तरं फेनमीनौ इत्यनेन सूत्रेण एतत् शब्दद्वयं तत्र स्फायि इति धातोः नगन्तः फेन इति शब्दः, किञ्च मीयहिंसायाम् इति धातोः नगन्तः मीन इति शब्दः अत्र निपातितः। तदनन्तरं तत्र कृषेर्वर्णे इति अग्रिमं सूत्रम् अस्माभिः पठितं। कृषेः नाम कृषधातोः वर्णार्थे नक् इति प्रत्ययः भवति। कृष्ण इति रूपं साधितं, णत्वादिकम् अपि तत्र विहितं। ततः बन्धेर्ब्रधिबुधिः च इति अग्रिमं सूत्रम् अस्माभिः पठितं। बन्धेः इति पञ्चम्यन्तं भवति। बन्धेः इति पञ्चम्यन्तात् तत्र नक् इति प्रत्ययः भवति। अपि च बन्ध इति धातोः ब्रधबुध इति एतद् आदेशद्वयं च भवति। ब्रध्ना बुध्ना इति उदाहरणद्वयं तत्र पठितं। ततः धापृवस्य ज्यतिभ्यो नः इति अग्रिमं सूत्रं पठितम्। अत्र धा इत्यादिभ्यः धातुभ्यः न इति प्रत्ययः भवति। धाना इति उदाहरणं, पर्णम् इति, वस्नः इति, पुनः वेनः, अत्नः, बाहुलकात् श्रोणः इत्यपि भवति इत्यादीनि उदाहरणानि अर्थसहितानि चर्चितानि। ततः लक्षेरट्च इति सूत्रमग्रिमं पठितं। तत्र लक्षधातोः चुरादिण्यन्तात् लक्षधातोः न प्रत्ययः भवति। तस्य अट् इति आगमः भवति। चान् मुट् इत्यपि केषाञ्चन मते भवति। अतः लक्षणं लक्ष्मणं नाम्नि चिह्ने च इति उदाहरणं तत्र दृष्टम्। ततः तत्र लक्षणा हंसयोषायां सारस्य च लक्षणा इति कोशवाक्यान्तरमपि तत्र उदाहरणत्वेन दृष्टं। तदनन्तरं वनेरिच्चोपधायाः इति अग्रिमं सूत्रम् अस्माभिः पठितं। वनधातोः न इति प्रत्ययः भवति। उपधायाः इदादेशश्च भवति। वेन्ना नदी इति उदाहरणं साधितं। ततः शिवेष्टेर्यूच इति सूत्रं पठितं। शिवधातोः न इति प्रत्ययः भवति। धातोः टेः यु इति आदेशः च भवति इति सूत्रस्य अर्थः दृष्टः। स्यूनः आदित्यः, नाम स्यून् इति उदाहरणं साधितम्। अत्र बाहुलकात् केवलः नः इत्यपि भवति। ततः ऊठी अन्तरङ्गत्वात् यणि गुणे सति स्योनः इत्यपि भवति इति तत्र विचारः कृतः। ततः कृवृजृसीदृप्न्यनि स्वपिभ्यो निध इति अग्रिमं सूत्रं पठितं।
कृ इत्येतेभ्यः धातुभ्यः कृ इत्यादिभ्यः धातुभ्यः न इति प्रत्ययः भवति। तस्य निरोधभावश्च भवति। क्रमशः कर्णः, वर्णः, जर्णः, सेना, द्रोणः, ततश्च पन्नः, अन्नं, स्वप्नः इत्यादीनि उदाहरणानि अत्र साधितानि। ततः धेट इच्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। धेट धातोः न इति प्रत्ययः भवति, धातोः इकारादेशश्च भवति। धेनः सिन्धुर्नदीधेना इति उदाहरणद्वयं तत्र दृष्टं। ततः त्रिषि शुषि रसिभ्यः कित् इति, नाम न प्रत्ययः त्रिष्यादिभ्यः धातुभ्यः भवति, तस्य च किद्वद्भावः भवति। अतः तृष्णा, शुष्णः, वह्निः, ततः नैव तृष्णः, शुष्णः, रस्नम् इमानि उदाहरणानि तत्र साधितानि। ततः सुयो दीर्घश्च इति अग्रिमं सूत्रं पठितं। तत्र सुधातोः न इति प्रत्ययः भवति, धातोः दीर्घश्च भवति, सूना इति उदाहरणं साधितं। ततः रमेस्तथा इति सूत्रं पठितं। रमधातोः न प्रत्ययः भवति, धातोः तकारादेशश्च। रमयति इति रत्नम् इति अणन्तादिदं भवति। ततः रासना, सासना, स्थूणावीणाः इति सूत्रेण रासनादयः चत्वारः शब्दाः न प्रत्ययान्ताः निपातिताः। इमानि एव च उदाहरणानि भवन्ति। अर्थचर्चा अस्माभिः ग्रन्थे कृता। ततः गादाभ्याम् इष्णुच् इति सूत्रं पठितं। गै अपि च दा आभ्याम् इष्णुच् इति प्रत्ययः भवति। गेष्णुः, देष्णुः इति उदाहरणद्वयं क्रमशः गायनदात्रोः अर्थयोः साधितं। ततः कृत्यशूभ्यां क्स्नः इति अग्रिमं सूत्रं पठितं। कृत् अपि च अश आभ्यां क्स्नः प्रत्ययः भवति। तत्र कृत्सनम्, अक्षणम् इति उदाहरणद्वयं साधितं। ततः तिजेर्दीर्घश्च इति पठितं। तिजधातोः क्स्नप्रत्ययः भवति, धातोः दीर्घञ्च भवति, कुत्वादिकं कृत्वा तीक्ष्णम् इति रूपं साधितं। ततः श्लिषेरच्चोपधायाः इति सूत्रं पठितं। श्लिषधातोः क्स्न इति प्रत्ययः भवति, उपधायाः च अकारादेशोऽपि भवति, श्लक्षणम् इति रूपं तत्र साधितं। ततः परं तत्र इदमेव गतपाठस्य अन्तिमं सूत्रमस्माभिः पठितम्। इतः अग्रे सूत्राणि पठनीयानि सन्ति। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। गादाभ्याम् इष्णुच् गैशपते डुदायदाने आभ्याम् इष्णुच् प्रत्यय इत्यर्थः। गेष्णुरिति आदुगुणे रूपं कृत्यशुभ्यां क्स्नः कृतिछेदने अशुव्याप्तौ आभ्यां क्स्नप्रत्यय इत्यर्थः। कृत्स्नं कित्वान्नोवधागुणः अक्षणमिति वृश्चेदिषत्वे षड्होरितिकत्वे कवर्गात् परत्वादशत्वे रसाभ्यामिति अणत्वे च रूपं। तिजेर्दीर्घश्च तिजनिशाने अस्मात् क्स्नप्रत्ययः धातोर्दीर्घश्च इत्यर्थः। श्लिषेरच्चोपधायाः श्लिष आलिङ्गने अस्मात् क्स्नप्रत्ययः धातोरुपधायाः अकारश्च इत्यर्थः। तत्र आकारः इत्युक्तं, परन्तु अकार इति वक्तव्यम् इति। तत्र एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे उणादिप्रकरणस्य तृतीयस्य पादस्य प्रथमः पाठः सम्पन्नः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्य तृतीयस्य पादस्य द्वितीयः पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रम् अस्माभिः अधुना पठनीयं वर्तते। व्याख्याता तत्र सूत्रं प्रति इङ्गितं करोति। यजिमनि मूले सूत्रं पश्यामश्चेत् तत्र यजिमनि शुन्धि दसि जनिभ्यो युज् इति अग्रिमं भवति तत्र सूत्रं। तत्र यजिमनि शुन्धि दसि जनिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। युज् इति तु प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र व्याख्याता सूत्रार्थं कथयति। यज् देवपूजनादौ मनज्ञाने
शुद्धौ दसु उपक्षये जनी प्रादुर्भावे एभ्यः युच् प्रत्ययः इत्यर्थः। सम्यक्। तर्हि उदाहरणानि पश्यामः। अर्थः ज्ञातः। यज धातुः युच्, यज् यु, यज्यु मूले कथयति यज्युरध्वर्युः। अध्वर्योः नामान्तरमिदं भवति यज्युः। ततः मन इति धातुः अग्रिमः युचि मन्युः दैन्ये क्रतौ कृधि। एतावत्सु अर्थेषु मन्यो इति शब्दः प्रयुज्यते। शुन्धधातुः युचि शुन्ध्युः कोऽर्थः अग्निः। ततः दसधातोः युचि दस्युः कोऽर्थः तस्करः। जन्युः तत्र जनधातोः युचि जन्युः इति च सिद्ध्यति। जन्युः शरीरी। प्रकृते यु इत्येतस्य अनादेशस्तु न भवति। सोऽयं विषयः अस्माभिः योरनाकौ इत्यत्र पठितः आसीत्। यतः तत्र उक्तं युः एतयोः अनुनासिकयोः क्रमात् अन अक एतौ आदेशौ स्तः। तत्र अनुनासिकत्वं प्रायः नास्ति। एवं खलु तत्र निरनुनासिकत्वं तु प्रतिज्ञानुनासिकाः पाणिनीयाः इति पुरस्कृत्यैव प्रवर्तनीयं स्यात् इति भाति। अथवा बाहुलकात् प्रकृते अनादेशाभावः। अस्तु। व्याख्याता यज्जुः इति योरनाकौ इति कथयनस्ति खलु। व्याख्यातापि कथयनस्ति इति इत्यनादेशस्तु न। तत्र यु इति उकारेत् संज्ञकयोः एव ग्रहणात्। तत्र किं कथयति योरनाकौ इति आदेशस्तु न भवति। आदेशस्तु न तत्र नाम को योरनाकौ इत्यत्र यु इति उकार इत संज्ञकयोः एव ग्रहणात्। ओहो तथा नाम तत्र उकारः इति संज्ञकः यस्य तादृशस्य एव तत्र ग्रहणं भवति। पूर्वं तु अनुनासिकविषयः कश्चन उक्तः अस्ति। उकारेत् संज्ञकयोः एव ग्रहणं चेत् तर्हि यु इत्येतस्य अथवा उ इत्येतस्य स्थाने न भवति। य अपि च व इति हल्भूतस्य स्थाने एव अनादेशः अयं भवति। अदेव अनुनासिकत्वं तयोः अनुनासिकत्वात् इत्वं तयोः भवति। उकारस्य इत्वं भवति। तादृशस्य स्थाने एव अनादेशः। प्रकृते तु युच् इत्येतस्य उकारः इति संज्ञकः न। एवं खलु। अतः अयमादेशः न भवत्यपि। अस्तु अग्रे किं वदति मन्युरिति मन्युशोकौ तु शुक् स्त्रियाम् इत्यमरः। अस्तु अन्यानि उदाहरणानि मूले उक्तानि एव सन्ति। मन्युशब्दस्यापि उदाहरणं मूले उक्तमेव। तत्र अग्रिमं सूत्रमधुना पठामः। व्याख्याता इङ्गितं करोति भृजि मृङ्भ्यां मूले पश्यामश्चेत् भृजि मृङ्भ्यां युक्त्युकौ इत्यस्ति। तत्र युजि मृङ्भ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। युक्त्युकौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। प्रकृते प्रत्ययौ सूत्रे एव वर्तेते। व्याख्याता कथयति भुजपालनाभ्यवहारयोः मृङ्प्राणत्यागे आभ्यां क्रमात् युक्त्युकौ प्रत्ययौ स्तः। खलु भुजधातोः युक् मृङ्धातोः त्युक् इति च। भुज्युर्भाजनम् इति मूले कथयति युकः कित्वा न गुणः लघुपदगुणो न भवति इति भावः। एवं मृत्युरपि इति कथयति। मृत्युः तत्र मृधातुः वर्तते त्युक्
तस्य च्यु इति अवशिष्यते। ह्रस्वस्य प्रतिकृतितुक् इत्यनेन तुगागमः भवति मृत्युः। भृज्युः मृत्युः इति उदाहरणद्वयं सिद्धं भवति। भाजनम् अर्थात् तत्र पात्रं भाण्डं वा। अग्रे अग्रिमं सूत्रं भवति व्याख्यायां मूले च सर्तेरयुः इति। सर्तेः इति पञ्चम्यन्तम्, अयुः इति प्रथमान्तं। तत्र व्याख्याता कथयति सृगतौ अस्मात् अयु प्रत्यय इत्यर्थः। तर्हि तत्र सृ अयु धातोः गुणः, सर अयु सरयु विभक्तिकार्ये कृते सरयुः नदी इति मूले कथयति। अयूरिति पाठान्तरं, तथा चेत् सरयूः इति सिद्ध्यति, ऊकारान्तत्वं भवति। व्याख्याता अग्रे कथयति युरिति युरिति अयुप्रत्यये। युरिति मूले क्व उक्तं? सर्तेः अयुः इत्युक्तं। युः इति पार्थक्येन तु नोक्तम्, अयुरिति वक्तव्यं वस्तुतः व्याख्याता। अस्तु, अग्रे किं कथयति? अयुप्रत्यये गुणः इति भावः। एवं खलु, धातोः गुणः भवति इति तावदेव। अग्रे अग्रिमं सूत्रं पठामः। पानीविषिभ्यः पः इति। तत्र पानीविषिभ्यः इति पञ्चम्यन्तं भवति, पः इति प्रथमान्तं भवति। व्याख्याता कथयति सूत्रार्थं पाने णीय प्रापणे विषुल् व्याप्तौ एभ्यः पप्रत्ययः इत्यर्थः। एवं खलु। तर्हि तत्र पादहतोः पप्रत्यये पापं मूले पश्यतु। पाति रक्षति अस्मात् आत्मानम् इति पापम्। यस्मात् सर्वोपि बुद्धिमान् विद्वान् अथवा धर्माचारी कश्चन आत्मानं रक्षति, तत् पापं भवति इति भावः। तद्योगात् पापः इति कथयति। पापशब्दः पुल्लिङ्गे भवति, परन्तु तत्र तु अर्थान्तरं किञ्चित् गच्छति। प्रायः तद्योगात् पापः इत्येतस्य अयमभिप्रायः यत् पापम् अस्य अस्ति इति अर्ष आदित्वात् अचि सति पापः इत्यपि भवति प्रयोगः इति भावः। सा च व्यवस्था तद्धितेषु पठिता वर्तते। नी इति अस्ति, नेपः पुरोहितः इति उच्यते। नीप् इति सिद्ध्यर्थमाः बाहुलकादिति मूले उक्तं खलु। बाहुलकात् गुणाभावे नीपो वृक्षविशेषः। ओ तथा एवं खलु कथयति मूले। व्याख्याता कथयति तूलञ्च नीपप्रियककदम्बास्तु हलिप्रिय इत्यमरः इति भवति। तर्हि नीपा विष इति अस्ति खलु अग्रे धातुः, विषुल्लु व्याप्तौ इति धातुः। तस्मात् पप्रत्यये वेष्प लघुपदः गुणः भवति। वेष्पः पानीयम् इति भवति। तर्हि नीपः अर्थात् वृक्षविशेषः गुणाभावपक्षे, गुणे तु सति नेपः तस्य अर्थः भवति पुरोहितः इति। सम्यक्। ततः अग्रे मूले व्याख्यायां च सूत्रं दृश्यते च्युवः किच्च इति। तत्र च्युवः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। कित् इति प्रथमान्तं भवति, च इति अव्ययं भवति।
पानी इति इत्यादि सूत्रात् पः इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति चुङ्गतौ अस्मात् पः स्यात् स च कित् स्यात्। सम्यक्। कित्वान्न गुणः तावदेव। तर्हि तत्र चुङ् धातु चुङ्गत्यर्थकः च्युप च्युपः वक्त्रम् इति। वक्त्रम् अर्थात् मुखम् इत्यर्थः। च्युपः इत्यपि विशिष्टः प्रयोगः अस्माभिः ज्ञातः। अग्रे सूत्रं भवति स्तुवो दीर्घश्च। पानी इत्यस्मात् पः इत्यनुवर्तते। व्याख्याता कथयति ष्टुञ् स्तुतौ अस्मात् पः स्यात् धातोर्दीर्घश्च इत्यर्थः। ष्टुञ् स्तुतौ तर्हि ष्टु प वस्तुतः मूल धात्वादेशः सः इति कृत्वा स्तु त धातोः दीर्घः स्तु प दीर्घो च भवति। स्तूपः समुच्छ्रायः इति मूले उच्यते। तत्र व्याख्याता कथयति फेनस्तूपौ सयूपकौ इत्यमरः। अस्तु। अग्रे शुश्रूभ्यां निच्च इति। शुश्रूभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं निच्च इति। नित् इति प्रथमान्तं च इति च अव्ययपदं भवति। तत्र षुञ् अभिषवे व्याख्यातसूत्रार्थं कथयति। अत्रापि तदेव पानी इत्यस्मात् प इति अनुवर्तते। षुञ् अभिषवे श्रुहिंसायाम् आभ्यां पः स्यात् नाम पप्रत्ययः स च निद् भवति। चा दीर्घश्च इत्यर्थः नित्स्वरार्थं नित्करणं दीर्घोऽपि च भवति। तर्हि षुञ् अभिषवे तत्र धात्वादेशः इति कृत्वा सुप दीर्घः भवति सूपः। मूले उक्तं चात् कित् नाम कित्वमपि भवति अतः गुणः न भवति इति भावः। बाहुलकात् उत्त्वं क्व शूर्पम् इत्यत्र व्याख्याता कथयति धातोर्दीर्घविधि सामर्थ्यान्न गुणः क्व सूप इत्यत्र इति भावः। शूर्पम् इत्यत्राह किमाह बाहुलकादुत्वम् इति रपरत्वं दीर्घञ्च यतः धातुः कः श्रु प्रत्ययः कः प एवं खलु। तर्हि बाहुलकात् उत्त्वं प्रकृते भवति। प्रकृतसूत्रेण तु किमुक्तं न पप्रत्ययः भवति सः नित् भवति च दीर्घश्च। रपरत्वं दीर्घत्वं च अतः शूर्प विभक्तिकार्ये कृते शूर्पम् इति सिद्ध्यति। एवं खलु। तत्र शूर्प इति तृणनिर्मितः पात्रविशेषः भवति। लौहादिभिः अपि निर्मीयते अद्यत्वे। ततः अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च दृश्यते कुयुभ्यां च। तत्र कुयुभ्याम् इति पञ्चम्यन्तं च इति अव्ययपदं भवति। पानीविषिभ्यः इत्यादितः पः इत्यनुवर्तते। स्तुवो दीर्घश्च इत्यतः दीर्घः इति च अनुवर्तते। तत्र व्याख्याता सूत्रार्थं कथयति कुशब्दे युमिश्रणे आभ्यां पः स च नित् धातोर्दीर्घत्वं चेत्यर्थः। सम्यक्। तूदस्तु यूपः कम्मुकः इत्यमरः। मूले उक्तं किं कुवन्ति मण्डूकाः अस्मिन् कूपः। कुधातुः प दीर्घश्च गुणः न भवति दीर्घविधिसामर्थ्यात् तथा कूपः। अग्रिमं एतस्मात् यूपः इति खलु।
तत्र मूले कथ्यते युवन्ति बध्नन्ति अस्मिन् पशुम् इति यूपः यज्ञस्तम्भः यूप इत्युच्यते। अस्तु, व्याख्यात्रा तु अमरकोशपङ्क्तिः प्रदत्ता भवतु। अग्रे व्याख्याता इङ्गितं करोति। खष्पशिल्प मूले सूत्रं पश्यामश्चेत् खष्पशिल्पषष्प बाष्प रूपपर्पतल्पाः प्रथमविभक्तेः बहुवचनान्तं भवति। खष्पादीनाम् इतरेतरयोगद्वन्द्वः अत्र भवति। व्याख्याता कथयति खनु अवधारणे शीलसमाधौ शशुहिंसायां बाध्रविलोडने रु शब्दे पृपालनपूर्णयोः तलप्रतिष्ठाकरणे चुरादिनन्तः एते पप्रत्ययान्ताः इत्थं निपात्यन्ते इत्यर्थः। इत्थमित्यत्र मम पुस्तके अनुस्वारः लुप्तः अस्ति, भवन्तः स्थापयन्तु। नाम यथा पठिताः वर्तन्ते तथा निपात्यन्ते इत्यर्थः। निपातनमेव आह खनतेर्ककारस्येति तत्र मूले अपि उक्तमादौ सप्तैते पप्रत्ययान्ताः निपात्यन्ते, ततः खनतेर्नकारस्य षत्वं खनप खष्प खष्प इति सिद्ध्यति। खष्पौ क्रोधबलात्कारौ इति तस्य अर्थः उक्तः। व्याख्याता कथयति खष्पः क्रोधे बलात्कारे इति विश्वकोशादाः खष्पौ क्रोधबलात्कारौ इति। शीलतेर्ह्रस्वश्च व्याख्याता कथयति शिल्पमित्यत्राह शीलतेर्ह्रस्वश्च मूले उक्तवान् खलु। ह्रस्वनिपातनसामर्थ्यात् किदित्यनुवर्तनाद् वा गुणाभावः नाम गुणः न भवति। अतः शिल्पं कौशलम् इत्येव भवति, नाम शिल्पम् इत्येव भवति, शेल्पम् अन्यथा भवति स्म इति भावः। ततः षष्पशब्दविषये कथयति। मूले उक्तं खलु शशुहिंसायां निपातनात् षत्वं, तदेव व्याख्याता अपि कथयति षष्पमित्यत्र आह निपातनात् षत्वमिति। शसप षत्वं षष्प षष्पं बालतृणङ्घासः इत्यमरः इति कथयति। ततः बाष्प इत्यत्राह बाधतेरिति। ततः पूर्वमूलेऽपि उक्तवान् खलु षष्पं बालतृणं प्रतिभाक्षयश्च। ततः किं बाधतेः शः नाम बाध्रविलोडने धातोः शप्रत्ययः बाध ष। बाष्पो नेत्रजलोष्मणोः बाष्पञ्च इति, नाम तत्र धकारस्य धातोः यः धकारः अस्ति तस्य स्थाने षकारः निपात्यते। अतः प्रकृते बाष्पमूष्माश्रुकशिपु इत्यमरः शेषं स्पष्टम् इति च कथयति व्याख्याता। नाम बाष्प रूप इति अस्ति खलु रौतेर्दीर्घः नाम रुधातोः पप्रत्ययः दीर्घश्च भवति, रूप इति शब्दः सिद्धः भवति। ततः रूपं स्वभावे सौन्दर्ये इत्यस्ति खलु। तद् उदाहरणमेव दत्तं, तस्य अर्थः उक्तः तावदेव। ततः पर्पशब्दः साध्यते खलु, तत्र कथयति पृ नाम पृ इति धातुः वर्तते, पृपालनपूर्णयोः। तर्हि पप्रत्ययः गुणः च भवति पर्प। पर्पं गृहं बालतृणं पङ्गुपीठं च इत्युक्तम्। एतावन्तः अर्थाः भवन्ति इति भावः। अग्रे अन्तिमं तल्प इति अस्ति खलु, तलप्रतिष्ठाकरणे चुरादिणिचः लुकु इति कथयति। तल्पं शय्याट्टदारेषु इति। तत्र शय्या इति अर्थः भवति भवनम् इति अर्थः भवति, दाराः
इति च अर्थः भवति अस्य शब्दस्य इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। व्याख्याता इङ्गितं करोति स्तनि ऋषिपुषि। तत्र मूले समग्रं सूत्रं पश्यामश्चेत् स्तनि ऋषिपुषि गदिमदिभ्यो णेरित्नुच् इत्यस्ति। तत्र स्तनि ऋषिपुषि गदिमदिभ्यः इति पञ्चम्यन्तं णेः इति तत्र पञ्चम्यन्तम् इत्नुच् इति प्रथमान्तं पदं भवति। तत्र सूत्रार्थं कथयति व्याख्याता। स्तनदेवशब्दे हर्षतुष्टौ पुषपुष्टौ मदीहर्षक्लेपनयोः गदीदेवशब्दे एभ्यः ण्यन्तेभ्यः इत्नुच् स्यात्। इत्नुचि कृते णेरयादेशविधिं स्मारयति इति। अयामन्तेति णेरयादेशः सूत्रम् अस्माभिः सुष्ठुतया पूर्वं पठितमस्ति। अयामन्ताल्वा यत्नविष्णुषु इति। सम्यक्। स्तनयित्नुर्बलाः कः इत्यमरः इति उदाह्रीयमाणं वर्तते। नाम मेघः इति भावः। तर्हि स्तनधातोः इत्नुच् नाम ण्यन्तात् स्तनि इत्नु तत्र णेः अयादेशः स्तनय इत्नु स्तनयित्नु। णेः अयादेशः नाम णेरणीट् इति लोपः यथा न प्रवर्तेत तस्य अपवादः सः पूर्वं पठितः अस्ति। ततः हृषधातोः नाम हृषि इति ण्यन्तात् धातोः हर्षयित्नुः पुत्रः इति वा सुवर्णमिति वा अर्थः तस्य भवति। तथा पुषपुष्टौ इति धातोः नाम पुषि इति ण्यन्तात् पोषयित्नुः पोषकः यः भवति सः अथवा कोकिलस्यापि नामान्तरं भवति। गदयित्नुः वावदूकः गदयित्नुः इति एकम् उदाहरणम्। अग्रिमः धातुः कः? गद् इति। वस्तुतः अन्तिमः धातुः गदि तदनन्तरं मद् इति अस्ति। गदि इत्यस्मात् इत्नुचि गदयित्नुः इति। गदयित्नुः इत्येतस्य वावदूकः इति अर्थो भवति। अतः पूर्णविरामः यः स्थापितः अस्ति मूले सः अपसारणीयः। गदयित्नुः अर्थात् वावदूकः इति भावः। अतः तत्र अधिकः यः वदति सः गदयित्नुः इति भवति अथवा वावदूकः इति भवति। अन्तिमः मदीहर्षे हर्षग्लेपनयोः इति धातुः। मदयित्नुः मदिरा इति। मदधातु मदि इति ण्यन्तात् इत्नुच् मदयित्नु इत्नुचः इत्नु इति अवशिष्यते सर्वत्रापि। उदाहरणानां सिद्धौ विशेषः नास्ति इति कृत्वा व्याख्यातरा तत्र न उक्तः विशेषः, परन्तु अर्थचर्चा कोशपुरस्सरं यथा सर्वत्र क्रियते तथा न कृता मूले अथवा व्याख्यायाम्। अतः अत्र कोशाः इतोपि अर्थविस्तारार्थम् अस्माभिः स्वयमेव द्रष्टव्याः। अग्रे सूत्रं भवति गृहनिभ्यां क्तनुः इति। गृहनिभ्याम् इति पञ्चमीविभक्तेः द्विवचनान्तं भवति। क्तनुः इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र व्याख्याता कथयति सूत्रार्थं डुक्रीवर्णे हनिहिंसागत्योः आभ्यां क्तनुप्रत्ययः इत्यर्थः। क्तनु इति प्रत्ययो भवति। रूपाणि कृत्नुः शिल्पी कृधातोः क्तनु कित् सः अतः गुणः न भवति। तदेव कथयति कित्वान् न गुणः कर्तेत्यर्थः। शिल्पी विशेषः। हत्नुर्व्याधिः शस्त्रञ्च इति।
एवं खलु। तर्हि हन् क्तनु हन् तनु अनुदात्तोपदेशो अनतितनोत्यादिनाम् अनुनासिकलोपो झलिङीति इति कथयति। इत्यादिना अनुनासिकलोपः हत्नु विभक्तिकार्यकृते हत्नु इति सिद्ध्यति। ततः अग्रिमं सूत्रं पश्यामः। गमेः सन्वच्चा इति भवति। गमेः इति पञ्चम्यन्तं, सन्वत् इति नैव सन्वत् इति अव्ययं, च इति प्रथमान्तं भवति। प्रकृते आम् क्तनु गृहनिभ्यां क्तनुः इत्यतः क्तनुः इति अनुवर्तते। सूत्रार्थः उच्यमानः अस्ति व्याख्यात्र गम्लुगतौ अस्मात् क्तनुप्रत्ययः स च सन्वद् भवति इत्यर्थः। एवं खलु। उदाहरणं जिगत्नुः सन्वद्भावकारणात् धातोः द्वित्वम् अभ्यासकार्याणि च भवन्ति। व्याख्यातः कथयति जिगत्नुरिति तद् अनुदात्तोपदेशेत्यादिना अनुनासिकलोपः सन्वद्वाद्वित्वम् अभ्यासाकारस्य इत्वादिकार्यम् इति भावः, सन्यतः इत्यादिकमिति भावः। एवं खलु इति एतदेव अत्र उदाहरणं भवति। अग्रे परन्तु जिगत्नुः इत्येतस्य अर्थः कः? प्राणः अथवा जीवनम्। अस्तु, अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते दाभाभ्यां नुः इति। दाभाभ्याम् इति पञ्चम्यन्तं, नुः इति प्रथमान्तं। तत्र दाभाभ्यां अत्र दा अपि च भा एतद् धातुद्वयं विवक्षितं वर्तते। तत्र व्याख्याता सूत्रार्थं कथयति बुदायदाने भादीप्तौ आभ्यां नु प्रत्यय इत्यर्थः। एवं खलु। भानुर्हंसः सहस्रांशुः इत्यमरः। परन्तु ततः पूर्वमपि उदाहरणमस्ति मूले। दानोर्दातः दानोर्दाता, यः दानं करोति सः दानुः भवति। सम्यक्। ततः भानुः भाधातुः नु प्रत्यये भानुः इति सिद्ध्यति। दानुः भानुः। ततः एतद्वयमेव अत्र वर्तते। अग्रिमं सूत्रं पश्यामः। वचेर्गश्च इत्यस्ति। वचेः इति पञ्चम्यन्तं भवति, गः इति प्रथमान्तं, च इति अव्ययं भवति। दाभाभ्यां नुः इत्यतः नु इत्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति वच परिभाषणे अस्मात् नु प्रत्ययः मकारश्चान्तादेशः इत्यर्थः। अतः वग्नुः मकारश्च किं वचेर्गश्च इति खलु। मकारः इति न स्यात्, मकारश्चान्तादेशः न, गकारः अन्तादेशः इति वक्तव्यम्। अतः एव वग्नुः इति सिद्ध्यति खलु। वच् नु ततः चकारस्य गकारादेशे सति वग्नु इति सिद्ध्यति। अतः व्याख्यायां लेखनदोषः जातः अस्ति। अस्तु, अग्रे सूत्रं धेट इच्च इति। धेटः इति पञ्चम्यन्तम्, इति इति प्रथमान्तं, च इति अव्ययं भवति। दाभाभ्यां नुः इत्यतः नुः इत्यनुवर्तते। तत्र व्याख्यातसूत्रार्थं कथयति धेटपाने अस्मान् नु प्रत्ययः स्यात् इकारश्चान्तादेशः। आदेच इति आत्वे प्रसक्ते तदपवादोऽयं कः इकारादेशः। धेनुः स्यान्नवसूतिका इत्यमरः। धयति ताम् इति धेनुः कः? गोशावकः अथवा सर्वोऽपि लोकः तस्याः क्षीरं पिबति खलु। अस्तु, अग्रे सुवः कित् इति अस्ति सूत्रं। सुवः इति पञ्चम्यन्तं, कित् इति प्रथमान्तं। व्याख्याता कथयति शुं प्राणिप्रसवे
शूं प्राणिप्रसवे अस्मात् नुप्रत्ययः स च किद् भवति इत्यर्थः। सूनुरिति कित्वान् न गुणः एवं खलु। सूनुः पुत्रे अनुजे रवौ अनुजार्थे अपि प्रयुज्यते, रव्यर्थे अपि प्रयुज्यते। तदेव धात्वादेशस्य इत्यनेन सत्वं भवति, अन्यः विशेषः नास्ति। अग्रे सूत्रमस्ति मूले व्याख्यायां च जहातेर्द्वेन्तलोपश्च। जहातेः पञ्चम्यन्तं, द्वे इति प्रथमान्तम्, अन्तलोपः इति प्रथमान्तं च इति अव्ययम्। सम्यक् एतदेव सूत्रम्। प्रकृतेपि धावःभ्यां नुः इत्यतः नुः इत्येन वर्तते। व्याख्याता कथयति ओहाक् त्यागे अस्मान् नु प्रत्ययः। धातोर्द्वित्वम् अन्तस्य आकारस्य लोपश्च इत्यर्थः। नु प्रत्ययस्य कित्वेपि अनजादित्वात् आतोलोपीटि च इति आकारलोप अप्राप्तेः अयमारम्भः इति भावः। नु प्रत्ययस्य कित्वे अपि अनजादित्वं तस्य वर्तते खलु। यतः कित्वम् अत्र अनुवृत्त्या स्वीक्रियते, परन्तु अजादित्वं नास्ति, अतः आतोलोपीटि च इति न प्रवर्तते, अतः अयमारम्भः कृतः वर्तते इति भावः। जह्नुः इति साध्यते एवं खलु। तर्हि जहातिदोषान् नाम कश्चन राजर्षिविशेषो भवति। हा इति धातोः नु प्रत्ययः, धातोः द्वित्वं हा हा नु, अपरस्य हा इत्येतस्य आकारस्य लोपः, हा ह नु, अभ्यासह्रस्वः हा नु, अभ्यासचर्तम् अभ्यासच्युत्वम् अभ्यासचर्च इत्यादिकं कृत्वा जह्नु विभक्तिकार्ये कृते जह्नुः। तदेव व्याख्याता कथयति जह्नुरिति धातोर्द्वित्वे आलोपे च रूपम्। सम्यक्। अग्रे सूत्रं भवति स्थोणुः इति। व्याख्यायां विसर्गः युक्तः दृश्यते, तन्न युज्यते। स्थः स्थः इति पञ्चम्यन्तम्, अणुः इति प्रथमान्तम्। व्याख्याता सूत्रार्थं कथयति ष्ठागतिनिवृत्तौ अस्मात् णुः स्यात् इत्यर्थः खलु। क्वचित् तु स्थाणुरित्येव पाठः इति कथयति। नव तत्र परन्तु प्रकृते उदाहरणं किं नाम सूत्रस्य स्थाणुः इत्येव पाठः, नाम निपातनमेव, तदेव कथयति अग्रे। तस्मिन् पाठे यद्यपि अत्र स्थाधातोः नुप्रत्ययणत्वं निपात्यते इति वक्तुं शक्यते, तथापि उत्तरसूत्रानुवृत्त्यर्थं णुप्रत्ययविधानमेव वरम्। सम्यक् अस्तु। अतः स्थोणुः इत्येव वरं। तर्हि स्थाणु प्रकृते तदेव विभक्तिकार्ये कृते स्थाणुः इति सिद्ध्यति। स्थाणुः कीले स्थिरे हरे, कीलः स्थिरः हरः एतावन्तः अर्थाः स्थाणुशब्दस्य भवन्ति एवं खलु। ततः अग्रे सूत्रं भवति, व्याख्याता इङ्गितं करोति अजिवृरी मूले पश्यामः चेत् अजिवृरीभ्यो निच्चा इति। प्रकृते स्थोणुः इत्यतः णुः इत्येन वर्तते। अजिवृवरीभ्यः इति पञ्चम्यन्तं, नित् इति प्रथमान्तं, च इति च अव्ययं पदं भवति। सम्यक्। ततः अग्रे सूत्रार्थं कथयति अजगतिक्षेपणयोः भृङ् सम्भक्तौ री गतिरेषणयोः एभ्यः णुर्नित् स्यात् इत्यर्थः। एभ्यः विहितः णुप्रत्ययः निद् भवति इति।
ततः तदेव इदानीम् उदाहरणं पश्यामः। नित्करणं कुतः इति चेत् नित्तं स्वरार्थमिति कथयति। अग्रे कथयति व्याख्याता अजधातोरुणप्रत्ययाः अजेर्वि इति नाम अजेर्व्यघञपोः इत्यनेन वि आदेशः भवति। अतः वि णु गुणः वेणुः इति व्याख्याता अग्रे कथयति वेणुमस्करतेजनाः इत्यमरः इति। एवं खलु वंशः वंशी वा इति अर्थाः भवन्ति। तेजनाः इति तेजना इति एतस्य तु अर्थः द्रष्टव्यः। अयमेव अर्थः, परन्तु कदाचित् अर्थान्तरेपि प्रयुक्तं स्यात् वा इति। अस्तु, मूले कथयति वर्णुर्नददेशभेदयोः इत्यस्ति। वर्णशब्दः तद्धितेषु पठितः अस्माभिः। तर्हि अत्रापि वृधातोः णुप्रत्ययः धातोः गुणः वर्णु वर्णु नाम वर् प्लस् वर्धनं णु वर्णु इति भवति इति भावः। नददेशः नददेशभेदः नददेशविशेषार्थे प्रयुज्यते। ततः री गतिरेषणयोः इति धातुः खलु। णुप्रत्यये रेणुर्द्वयोः स्त्रियां धूलिः इति। एवं खलु इति अत्र विशेषः भवति। अग्रे सूत्रं भवति विषयः किच्च स्थोणुः इत्यतः णुः इत्यनुवर्तते। विषयः इति पञ्चम्यन्तं, कित् इति प्रथमान्तं, च इति अव्ययपदं भवति। व्याख्याता कथयति सूत्रार्थं विश्लव्याप्तौ अस्मात् णुः स्यात् स च कित् चकारान्निच्च विष्णुरिति। व्याख्याता कथयति कित्वान् गुणः नित्यं स्वरार्थं विष्णुर्नारायणः कृष्णः इत्यमरः। अमरकोशे इत्थम् उक्तं वर्तते इति भावः। अग्रिमं सूत्रं भवति कृदाधारार्चिकलिभ्यः कः। व्याख्याता तु कृदाधारार्चिकलिभ्यः इत्येव कथयति। अस्तु, तत्र कृदाधारार्चिकलिभ्यः इति पञ्चमी बहुवचनान्तं भवति। कः इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। ततः तत्र सूत्रार्थः द्रष्टव्यः। डुक्रियकरणे डुदायदाने डुधायधारणपोषणयोः रादाने अर्चपूजायां करशब्दसङ्ख्यानयोः एभ्यः कप्रत्ययः स्यादित्यर्थः। तत्र कर्क इत्यादीनि उदाहरणानि साधनीयानि सन्ति। तत्र कथयति व्याख्याता ननु ककारप्रत्ययावयवककारस्य ननु कप्रत्ययावयवककारस्य लशक्वतद्धिते इति संज्ञा प्राप्नोति इत्यतः आह बाहुलकादिति। मूले बाहुलकात् कस्येति संज्ञा, बाहुलकात् न कस्य इति संज्ञा, नाम ककारस्य इति संज्ञा न भवति। प्रत्ययस्थः ककारः तथैव तिष्ठति भावः। तर्हि कृधातोः कप्रत्ययः गुणः भवति। कर्क विभक्तिकार्ये कर्कः, कर्कः धवलघोटकः इत्युक्तं मूले। व्याख्याता कथयति पृष्ठयः स्थौरीसितः कर्कः इत्यमरः। दाको दाता, दा धातोः कप्रत्ययः, द्वितीयः धातुः दा इति अस्ति। दाता कर्तरिप्रत्ययादिति भावः। ततः धाको नड्वान् आधारश्च, धः धातोः कप्रत्ययः धाक इति सिद्ध्यति। तस्य अनड्वान् इति अर्थः आधारः इत्यपि अर्थो भवति। सम्यक्। राका पौर्णमासी,
तत्र पूर्णे राका निशाकरे इत्यमरः इति कथयति। तदेव अत्र रादानेति धातोः कप्रत्यये राका अदन्तलक्षणे टापि सति राका इति भवति। एवं खलु। दाता इति तु इत्यपि स्त्रीलिङ्गे दाता, अत एव टाप् भवति खलु। कर्कः इति तु पुंसि साधितः दृश्यते। अतः एषा दाता इत्यपि प्रयुज्यते। व्याख्यातः कथयति दाक धाक राक इत्यत्र यद्यपि केणः इत्यनेन ह्रस्वः प्राप्नोति, तथापि बाहुलकान् न भवति इति भावः। सम्यक्। अग्रे धातुः भवति अर्चि। अर्चधातोः कप्रत्यये अर्कः। एवं खलु। कृदाधारार्चि। अर्च इत्येव अस्ति। तत्र प्रथमः ककारः क्व गतः? एवं खलु। यतः नैव चकारः अर्च इति धातोः कप्रत्ययः भवति। मानव मूलतः अत्र धातुरेव अर्च इति अस्ति। अतः चकारः प्रकृते क्व गतः इति जिज्ञासा भवति। अतः प्रत्ययस्तु क इति अस्ति खलु। न अत्र अयं व्याख्याता किमपि न कथयन् अस्ति। तत्त्वबोधिन्यामपि तथा किमपि न दृश्यते विशेषः। बाहुलकादेव चकारलोपः द्रष्टव्यो वा इति। अतः धातुः अर्च इति उक्तः वर्तते। केन? मूलेपि साक्षात् धारार्चि अर्चि नाम अर्चिनम् अर्च इति धातुः तत्र पूजार्थकः वर्तते। तर्हि चकारः चेत् प्रकृते तर्हि अथवा तस्य लोपः भवति वा इति द्रष्टव्यम्। हलो यमाय्यमि लोपः तत्तु न भवति। ककारस्य यमि अन्तर्भावाभावात्। झरोझरि सवर्णे हलः परस्य झरः लोपः स्यात् झरि सवर्णे। तर्हि हल्कः रेफः ततः परतः ककारः नाम चकारस्य कुत्वेन लब्धः यः ककारः कुत्वं भवति वा इत्यपि चिन्तनीयम्। पदान्ते झलि प्रायः भवेत्। अतः यः पूर्वककारः अस्ति सः किं झर् प्रत्याहारे अन्तर्भवति वा? एवं तर्हि तस्य लोपः स्यात्। परन्तु किं तेन सूत्रेण नित्यलोपः क्रियते वा अथवा विकल्पेन क्रियते इति चेत् अन्यतरस्यामेव क्रियते। तथापि प्रथमककारः अत्र श्रूयेत नाम चकारस्य कुत्वात् ककारः अत्र श्रूयेत इति भाति। तथा चेत् अर्क इत्यपि स्यात् ककार द्विककारयुक्तं रूपम्। अतः एतत् चिन्तनीयम्। अस्तु। कल्कः पापाशये वातयोः धातुः कः? कल् इति अस्ति खलु। कलशब्दसङ्ख्यानयोः पापाशयार्थे प्रयुज्यते। पापाशये पापे दम्भे विट्किट्टयोरपि इति कथयति मूले। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं भवति सृ वृ भू शुषि मुषिभ्यः कक्। अयं कक् इति प्रत्ययः वर्तते। सम्यक्। अयं कित् वर्तते। अस्य क इत्येव अवशिष्यते। नाम अन्त्यः ककारः लुप्यते। प्रथमस्तु बाहुलकान् न लुप्यते। सृ वृ इत्यादि प्रथमे सूत्रे पञ्चमी विभक्तिः भवति। व्याख्याता कथयति अर्थम्। सृगतौ वर्णे भूसत्तायां शुषशोषणे मुष स्तेये एभ्यः कक् प्रत्ययः इत्यर्थः।
कित्त्वं गुणाभावार्थम् इति। प्रकृते यत् कित्त्वं भवति तत् गुणस्य अभावार्थं भवति इति भावः, गुणः न भवति इति भावः। उदाहरणानि पश्यामः। सृक इति मूले पश्यन्तु। सृक उत्पलवातयोः, एवं खलु। ततः वृधातोः वृकः श्वापदकाकयोः, भू इति अस्ति खलु ककि भूकं छिद्रं, शुषधातोः कप्रत्यये शुष्कः, अयं तत्र शुषः कः इत्यनेन कतान्तोऽपि सिद्ध्यति खलु, शुष्कः। मुषधातोः मुष्कः अण्डम्, अण्डस्य नामान्तरं भवति मुष्कः। एते विशिष्टाः शब्दाः अत्र दृष्टाः। अग्रे सूत्रं भवति शुकवल्कोल्काः, प्रथमाविभक्ते बहुवचनान्तं भवति। इतरेतरयोगद्वन्द्वः अत्र भवति। व्याख्याता कथयति शुभशुम्भभाषणे वलवल्लसंवरणे उषदाहे एते कक् प्रत्ययान्ताः निपात्यन्ते, निपातनमेवाह शुभेरन्त्यलोप इति। मूले शुभे नाम शुभधातुः कक् प्रत्ययः इति, अन्त्यस्य नाम भकारस्य लोपः भवति, शुकः इति सिद्ध्यति। सम्यक्। वलसंवरणे अथवा वल्लसंवरणे इत्यस्मात् वल्कलम् स्त्रियाम् इति। व्याख्याता किं कथयति, भलोप इत्यर्थः नाम शुभ इत्यत्र कथने, शुक इत्यत्र कथने अस्ति। कित्वान्न गुणः ग्रन्थिपर्णं शुकं बर्हपुष्पं स्थौणेय कुक्कुरे इत्यमरः। वल्कमिति वल्कलमस्त्रियाम् इत्यमरः खलु। वृक्षादीनां शुष्क आवरणविशेषः, शुष्क आवरणविशेषः वल्कम् इत्युच्यते खलु, अथवा वल्कलं। प्रकृते वल्कम् इत्येव साध्यमानं वर्तते। उल्क इति अस्ति तृतीयः शब्दः निपातितः। तत्र उषदाहे तदेव मूले कथने उषदाहे शस्यलः, औषधः कप्रत्ययः शकारस्य लत्वं भवति। उल्का व्याख्याता कथयति प्राचिकोल्का पिपीलिका इत्यमरः। एते पर्यायशब्दाः अस्य शब्दस्य भवन्ति इति भावः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। इण्भीकापा, मूले पश्यामः चेत् इण्भीकापा शल्यतिमर्चिभ्यः कन् इत्यस्ति। प्रकृते इण्भीका इत्यादि प्रथमे पदे प्रथमं पदं पञ्चम्यन्तं भवति, कन् इति प्रथमान्तं भवति। व्याख्याता सूत्रार्थं कथयति इणगतौ निभिः भये कैशब्दे पापाने शलगतौ अत सातत्यगमने मर्च शब्दे चुरादिः एभ्यः कन् प्रत्ययः स्यात् नित्वरार्थं। सम्यक्। तर्हि इणधातोः तत्र उदाहरणं भवति एकः। इण् कन्, इणक धातोः गुणः एक, एके मुख्यान्यकेवलाः इति अमरकोशे उच्यते खलु। भी धातोः कनि भेकः, भेकमण्डूकमेषयोः अत्रापि गुणः भवति इति विश्वमेदिन्यां। कै शब्दे इत्यस्मात् कनि आदेश उपदेशति इति भवति, अतः काकः इति सिद्ध्यति। ततः पापाने इत्येतस्मात् पाकः, यदि पचधातुः घञ् अपि साध्यते पाकः। सम्यक्। शलगतौ इत्यस्मात् तत्र शिशुः न तथा न पचधातोः पाकः तस्य भिन्नः अर्थः। अत्र पाकशब्दस्य शिशुः इत्यर्थः वर्तते। अयमपि विशिष्टः शब्दः दृष्टः, एवं खलु, शिशुः इत्यर्थः। इदानीं शल् धातुः, ततः कन् प्रत्यये शल्कम् अर्थात् शकलं, एवं खलु। तदेव अवकरादिकं भवति खलु, तद् शल्कपदवाच्यं भवति अथवा खण्डविशेषः। ततः अत सातत्यगमने इत्येतस्य
अत्कः पथिकः शरीरावयवश्च इति अर्थद्वयं भवति। मर्च शब्दे इत्यस्मात् कनि मर्कः मर्च क अत्रापि चकारः प्रायः लोपितः वा इति भाति। अर्कः इत्यादिवदेव अत्रापि अस्ति। अर्कः मर्कः शरीरवायुः इति च कथयति। एवं खलु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भवामः। मङ्गलम्। श्रौत्रार्हन्ति चणिर्गुण्यैर्महर्षिभिरहरति विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे उणादिप्रकरणस्य तृतीयस्य पादस्य द्वितीय एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।